श्रोत्रविषये इदानीं विचारः क्रियते। आकाशम् एकं चेदपि सर्वेषां पुंसां कर्णषष्कुली रूपस्य अधिष्ठानस्य भेदः स्वीक्रियते इत्युक्तम्। ध्वनिना अधिष्ठान संस्कारः क्रियते। यद अधिष्ठानद्वारा ध्वनिना आकाशरूपस्य श्रोत्रस्य संस्कारः क्रियते, तस्यैव पुरुषस्य शब्दज्ञानं जायते इति निर्णयः कृतः। इदं तु अनुभवबलात् निश्चीयते इत्युक्तम्। इदानीम् एकमेव इन्द्रियम् इति पक्षः खण्ड्यते। न च अवश्यम् एकमेव इन्द्रियम् इति नास्ति। यद्यपि आकाशम् एकम् अनवयवञ्च, आकाशम् एकमेव, तस्य अवयवाः न सन्ति, तथापि तस्य प्रादेशिकैः घटादिभिः ये संयोगाः तेऽपि प्रादेशिकाः। आकाशः एकः, परन्तु घटादयः प्रादेशिकाः, न सर्वगताः, न विभवः। तैः साकम् आकाशस्य यः संयोगः वर्तते, सः संयोगः तावत् परिच्छेदकः, सः प्रादेशिकः। नाम तत्तद् घटसंयोगः आकाशे वर्तमानः प्रादेशिकः भवति। एवञ्च कर्णषष्कुलीनां भिन्नत्वात् तैः सह आकाश संबंधाः अपि प्रतिपुरुषं भिन्नाः इति कृत्वा तत्तदवच्छिन्न आकाशस्य श्रोत्रत्वात् यद्यपि आकाशस्वरूपम् एकं, तथापि तत्तदवच्छिन्न आकाशरूपाणां श्रोत्राणां भेदः भवति इति व्यवस्था सिद्धि। का व्यवस्था? अयं शब्दः अनेन पुरुषेण श्रूयते, अन्येन पुरुषेण न श्रूयते इति या व्यवस्था, सा व्यवस्था कथं भवति इति चेत् आकाशं यद्यपि एकं, तथापि कर्णषष्कुलीनां भेदात् तत्तदवच्छिन्न आकाशानां भेदः भवति इति कृत्वा तत्र व्यवस्था भवति। एवं नैयायिकपक्षम् आगतो वर्तते। नैयायिकपक्षः आगतः। एवम् अहङ्कारः एव इन्द्रियम् इति पक्षः वर्तते। आहङ्कारिकाणि इन्द्रियाणि इति पक्षः। एवं दिक् इन्द्रियम् इति पक्षः वर्तते, स्वकीयपक्षः। एवम् अहङ्कारभागे दिग्भागे वा श्रोत्रे द्रष्टव्यम्। नाम दिक् एका, अहङ्कारः व्यापकः स्यात्, परन्तु तत्तत् कर्णषष्कुली अवच्छिन्न दिक् भिद्यते, प्रतिपुरुषं भिद्यते इति कृत्वा कोऽपि दोषः नास्ति। अत्र पूर्वपक्षिणा उक्तं सकृच्च संस्कृतं श्रोत्रं सर्वान् शब्दान् प्रकाशयेत् इति। सकृच्च संस्कृतं श्रोत्रं सर्वान् शब्दान् प्रकाशयेत् इति उक्तमस्ति। तत्र उच्यते भवतः कः आशयः? श्रोत्रस्य संस्कारः जातश्चेत् तस्य श्रोत्रस्य सर्वशब्दं प्रति साधारणत्वात् गकारे उच्चारिते कुतः ककारः न श्रूयते इति प्रश्नः। श्रोत्रं तु संस्कृतं, सर्वे शब्दाः तेन प्रकाश्येरन् इति। तत्र उच्यते समीचीनं समाधानमिदं। ध्वनयः एकरूपाः न सन्ति, ध्वनयः विजातीयाः भवन्ति। कथं? ताल्वादिस्थानविशेष सम्पर्कात्। तत्र वर्णाः भिन्न भिन्न स्थानेषु उत्पद्यन्ते इति वदन्ति अन्ये।
एते तावत् वर्णाः न उत्पद्यन्ते वर्णाः व्यज्यन्ते इति वदन्ति। व्यञ्जकः भवति ध्वनिः। भिन्न भिन्न स्थान संपर्कवशात् विजातीयाः ध्वनयः विलक्षण सामर्थ्यात् निष्पद्यन्ते। तथा च किम् आयाति? कश्चिदेव ध्वनिः कस्यचित् शब्दस्य अनुगुणं संस्कारम् आधत्ते। कश्चिदेव ध्वनिः कस्यचित् शब्दस्य अनुगुणं संस्कारम् आधत्ते। न सर्वसाधारणम् इति उपलब्धि व्यवस्था स्वीक्रियते। एवमेव शब्द संस्कार पक्षः। तस्मिन्नपि पक्षे कश्चिदेव ध्वनिः कञ्चिदेव शब्दं संस्करोति। सर्वोऽपि शब्दः सर्वेण ध्वनिना संस्क्रियते इति न स्वीक्रियते। अतः सर्वान् शब्दान् संस्कृतं श्रोत्रं प्रकाशयेत् इति प्रश्नो वा? शब्दस्य संस्कारः भवति चेत् अविशेषात् सर्वे शब्दाः संस्क्रियन् इत्यपि प्रश्नः न कर्तव्यः। लोकेऽपि पश्यन्तु ग्राह्यग्राहकभावः स्वीक्रियते इन्द्रियाणां विषयाणां विषये। तत्र चक्षुः इन्द्रियं, चक्षुरिन्द्रियेण घटादयः गृह्यन्ते। चक्षुरिन्द्रियेण घटादयः गृह्यन्ते। तत्र समानेन्द्रियग्राह्याः विषयाः, समानेन्द्रियग्राह्याः घटपटादयः विषयाः। तत्रापि अभिव्यञ्जकव्यवस्था वर्तते। अभिव्यञ्जकव्यवस्था अस्ति। घटः पटः कुड्यं सर्वमपि एकेनैव इन्द्रियेण गृह्यते। तथापि अभिव्यञ्जकव्यवस्था वर्तते। कथं? सावित्रं हि तेजः घटादीनामेव अभिव्यञ्जकं न नक्षत्राणां। सत्यं वा? परन्तु नक्षत्रमपि चक्षुग्राह्यमेव। रात्रौ अस्माभिः नक्षत्राणि दृश्यन्ते। तत्र सावित्रं तेजः, सूर्यतेजः घटादीनामेव अभिव्यञ्जकं, नक्षत्राणां नाभिव्यञ्जकं। निम्बत्वक् चन्दनगन्धस्यैव अभिव्यञ्जिका न गन्धान्तराणां। निम्बत्वक् चन्दनगन्धस्यैव अभिव्यञ्जिका भवति, गन्धान्तराणाम् अभिव्यञ्जिका न भवति इति उच्यते। इदं तु अनुभवसिद्धम् इति सः ग्रन्थकारः लिखति, अस्माभिः द्रष्टव्यं। तस्मात् अदोषः न च शब्दसंस्कारे सर्वपुंसाम् उपलब्धिप्रसङ्गः। शब्दसंस्कारपक्षे अन्यः प्रश्नः कृतः। सर्वेषां शब्दानाम् उपलब्धिप्रसङ्गः इति एकः प्रश्नः। सः प्रश्नः समाहितः। सर्वेषां पुंसाम् उपलब्धिप्रसङ्गः इति अन्यः प्रश्नः वर्तते। एवञ्च तत्र घटः दीपेन अभिव्यक्तश्चेत् देवदत्तं प्रत्यपि प्रदर्शयति, यज्ञदत्तं प्रत्यपि दीपः घटं प्रदर्शयत्येव। शब्दसंस्कारपक्षे सर्वपुंसाम् उपलब्धिप्रसङ्गः इति प्रश्नः वर्तते। तत् समाधानं वदति। ध्वनयः प्रादेशिकाः। ध्वनयः कस्मिंश्चित् प्रदेशे एव वर्तमानाः। तद्देशे शब्दः संस्क्रियते, न सर्वत्र। अतः संस्कृतेन शब्देन यस्य इन्द्रियं सन्निकृष्टं स एव शृणोति नान्यः। संस्कृतेन शब्देन यस्य इन्द्रियं सन्निकृष्टं, प्रदेशभेदः वर्तते, शब्दः वर्तते, स च सर्वत्र भवतु। तथापि शब्दे संस्कारः प्रादेशिकेन ध्वनिना क्रियते। प्रादेशिकेन ध्वनिना कस्मिंश्चित् देशे शब्द संस्कारो जातः। संस्कृतेन शब्देन यस्य इन्द्रियं सन्निकृष्टं स एव शृणोति नान्यः इति उपपन्नम्। स एव शृणोति नान्यः इति उपपन्नम्। ज्ञायते वा?
तत्र शब्दः सर्वत्र भवति, ध्वनिः प्रादेशिकः। तत्र ध्वनिना कस्मिंश्चित् प्रदेशे शब्दः संस्कृतः। यथा घटेन आकाशम् अवच्छिद्यते तद्वत् घटेन सम्बद्धः आकाशः घटाकाशः भवति, अन्यः आकाशः घटाकाशः इति नोच्यते। शब्दस्य एकत्वेपि ध्वनेः भिन्नत्वात् ध्वनिना कस्मिंश्चित् देशे शब्दस्य संस्कारः जातः। एवञ्च संस्कारविशिष्टशब्दः यस्य पुरुषेण सन्निकृष्टः, यः पुरुषः स्वेन्द्रियद्वारा संस्कारविशिष्टशब्दे सन्निकृष्टो भवति तेन पुरुषेण गृह्यते इति। तत्र आदित्यवद्यौगपद्यम् इति सूत्रमस्ति। यथा एक एव आदित्यः नानादेशेषु अनेकैः गृह्यते तथा शब्दोऽपि गृह्यते इत्युक्तं सूत्रकारेण। तस्य विवरणं क्रियते। युगपद्देशभेदश्च स्यादेकस्यापि सूर्यवत् ये विन्ध्य निलया ये च कामरूपे व्यवस्थिताः प्राग्भागे हि आत्मनः सर्वैः उद्यन् भास्वान् निरीक्ष्यते प्रत्यग्भागे यथास्तं यत् मध्याह्ने चोपरि स्थितः भिन्नाश्च तेषां प्राग्भागाः तथा प्रत्यक् तथोपरि तेष्वस्य दृश्यमानस्य विस्पष्टा भिन्नदेशता। तत्र आदित्यवत् यौगपद्यम् इत्युक्तं। शब्दः एक एव भिन्नदेशस्थैः अनुभूयते इति अत्र सिद्धान्तः उच्यते। अस्य उदाहरणं भवति युगपद्देशभेदश्च स्याद् एकस्यापि सूर्यवत् इति। तत्र एकस्यापि शब्दस्य युगपद् देशभेदः भवितुमर्हति, सूर्यवत् इति। इदं स्पष्टं। सूर्यः एक एव देशभेदेन गृह्यते। विन्ध्यनिलयाः केचन विन्ध्यदेशे वर्तन्ते, केचन कामरूपे सन्ति। कामरूपदेशः नाम इदानीम् आसां देशः, तत्र सन्ति केचन। प्राग्भागे हि आत्मनः स्वस्य प्राग्भागे उद्यन् भास्वान् निरीक्ष्यते तथैव प्रत्यग्भागे अस्तं गतः दृश्यते मध्याह्ने च उपरि स्थितः दृश्यते। पश्यन्तु, एकः पुरुषः, तस्य प्राग्भागः प्रत्यग्भागः उपरि भागश्च भिन्न भिन्न एव। एक एव आदित्यः भिन्नदेशेषु दृश्यते। तदेव वदति एक एव आदित्यः भिन्न भिन्न देशेषु गृह्यते। भवता पृष्टं सत्वान्तरे यौगपद्यात् इति। तत्र देशभेदे सत्यपि युगपत् शब्दः गृह्यते, तत् कथं संगच्छते इति भवता पृष्टं। समाधानम् आदित्यवद् यौगपद्यम् इति। अयम् आशयः किमत्र उक्तमस्ति? युगपत् शब्दः गृह्यते भिन्नेषु देशेषु कथमिति प्रश्नः कृतः। आदित्यवद् गृह्यते इत्युक्तम्। आदित्यः भिन्न भिन्न देशस्थैः युगपत् गृह्यते इति। तर्हि किं वक्तव्यं तेन? युगपत् आदित्यः भिन्न देशस्थैः गृह्यते इत्येव वक्तव्यं। परन्तु प्राग्भागे हि आत्मनः सर्वैः उद्यन् भास्वान् निरीक्ष्यते प्रत्यग्भागे अस्तङ्गतः निरीक्ष्यते इत्युक्तं किल। कः अभिप्रायः इति चेत् तदेव स्वयं वदति। यस्मिन् यावद्दूरे देशे कैश्चित् सूर्योदयः दृश्यते तद्देशवर्तिनः अन्येपि ततः परस्तात् तावति पश्यन्ति ततोऽपि अस्ति भेदाभेदः। अयम् अन्यः विषयः।
पश्यन्तु देशभेदस्तु सूर्यस्य अस्ति इति प्रतिपादनार्थं मध्याह्ने सायंकाले भिन्न भिन्न स्थले दृश्यते इत्युच्यते। आदित्यस्य देशभेदः वर्तते इति प्रतिपादनार्थम् इदम् उक्तम्। देशभेदेपि युगपद् दृश्यते इति प्रतिपादनार्थं ये विन्ध्यनिलयाः ये च कामरूपे व्यवस्थिताः इति प्रथमतः उक्तम्। तत्र विषयद्वयम् एतैः श्लोकैः उच्यते। एकः विषयः आदित्यः युगपत् भिन्नेषु देशेषु गृह्यते इति एकः विषयः। द्वितीयः विषयः आदित्यः युगपत् भिन्नेषु देशेषु गृह्यते इति एकः विषयः। द्वितीयः विषयः आदित्यः भिन्न भिन्न देशेषु स्थितः भवति इत्यपि उच्यते। भिन्न भिन्न देशेषु स्थितः इत्यपि उच्यते। समाधानं किं? देशभेदेपि शब्दः एक एव इति समाधानम्। आदित्यवत् शब्दः एक एव देशभेदेपि इति समाधानम्। अवगतं वा? आदित्यस्य युगपत् भिन्नदेशेषु ग्रहणम् एको विषयः। आदित्यस्य भिन्नदेशत्वमपि वक्तव्यम्। आदित्यः एक एव एकस्मिन्नेव देशे अस्ति इति न वक्तव्यम्। अयं द्वितीयः विषयः। अन्यः विषयः उच्यते, कश्चन पुरुषः चेन्नईतः आदित्यं पश्यति, अन्यः पुरुषः अंडमानतः आदित्यं पश्यति। सर्वेपि समानदूरे एव पश्यन्ति। सर्वेपि यस्मिन् यावत् दूरे देशे कैश्चित् सूर्योदयो दृश्यते तद्देशवर्तिनः अन्येपि ततः परस्तात् तावति पश्यन्ति। उभयमपि अस्ति। यस्मिन् देशे चेन्नई देशे केचन सूर्यं पश्यन्ति, तद्देशे वर्तमानाः अन्येपि तावति दूरे पश्यन्ति। एवञ्च सर्वेपि समानदूरे एव सूर्यं पश्यन्ति। अन्योपि विषयः अंडमानतः पश्यति चेदपि तावत् दूरे एव पश्यति इति। सूर्याः अनेके भवन्ति इति न चिन्तनीयम्। कोऽपि जनः सः सूर्यः अस्मात् सूर्यात् भिन्नः इति न अनुभवति। तथा च पश्यतु, सूर्यः एकः एव नाना देशेषु उपलभ्यते इति प्रथमविषयः किल। तत्र कारणं वदति, उच्यते अतिदूरवर्तिनः अस्य यथावत् देशम् अजानन्तः स्वसन्निधिम् अध्यवस्यन्तः देशभेदं मन्यन्ते विस्पष्टञ्च एतत्। तत्र अतिदूरे वर्तिनः अस्य यथावत् देशम् अजानन्तः देशभेदं मन्यन्ते विस्पष्टञ्च एतत्। तत्र सूर्यः अत्यन्तं दूरे वर्तते। वस्तुतः सूर्यस्य देशः एतैः न ज्ञातः। अतः किं कुर्वन्ति, सूर्यः पार्श्वे वर्तते इति मन्यते। तत्र वृक्षस्य पार्श्वे सूर्यः अस्ति, पर्वतस्य पार्श्वे सूर्यः अस्ति इति मन्यन्ते। तदेव लिखति, यः अपराह्णे यस्मिन् यावत् दूरे देशे सूर्यं पश्यति, अपराह्णे यावत् दूरे देशे सूर्यं पश्यति, सः कथं पश्यति, अस्मिन् क्षेत्रे अस्मिन् पर्वते सूर्यः इति पश्यति। सः सवितारम् ईक्षमाणः एव, सवितारं पश्यन्नेव तत्र गच्छति। अस्मिन् पर्वते सूर्यः अस्ति इति जानाति, स्वयमेव गच्छति। तत्र तद्देशे गतः ततः परस्तात् तथैव तं पश्यति। पर्वतस्य समीपे गत्वा पश्यति, तत्रापि दूरे एव सूर्यः दृश्यते। तेन अवगम्यते सर्वेषां देशानाम् अग्रतः स्थितः असौ सन्निहितवत् अवभासते इति। ये च आदित्यापेक्षया स्तोकदेशाः पर्वताः, आदित्यस्तु बहुदूरे वर्तते, पर्वतस्तु स्तोकदेशः समीपदेशे वर्तते। तेऽपि पर्वताः द्वियोजनस्थितानां त्रियोजनस्थितानां च पुरुषाणां
तुल्यवत् अवभासन्ते पर्वतः दृश्यताम् द्वियोजनतः पर्वतः दृश्यते त्रियोजनतः पर्वतः दृश्यते त्रियोजनतः पर्वतः दृश्यते उभाभ्यामपि पर्वतः कथं दृश्यते तुल्यवत् अवभासते अवगतं वा दूरात् पर्वतं पश्यति 10 किलोमीटर तः पश्यति 12 किलोमीटर तः पश्यति अन्यः उभयोरपि पर्वतः समानदेशः एव भवति तथा च पर्वतस्य एकत्वेपि नानादेश उपलम्भः भवत्येव समीपं गत्वा पश्यतु तत्र भेदः दृश्यते तस्मात् देशात् पर्वतः किञ्चित् दूरे वर्तते अत्र समीपे वर्तते इति जानाति अयं पर्वतः स्तोकदेशः समीपदेशे वर्तते सूर्यस्तु अत्यन्तं दूरे वर्तते तथा एकमेव मुखं भिन्नेषु आदर्शेषु युगपद् दृश्यते भिन्नेषु आदर्शेषु एकमेव मुखं युगपद् दृश्यते इति तत्र बहवः आदर्शाः स्थाप्यन्ते एकं मुखं भवति ननु प्रतिबिम्बं नाम अर्थान्तरं तत्र दृश्यते प्रतिबिम्बम् इति बिम्बापेक्षया अधिकं तु नास्ति अस्ति इत्युक्तौ न तस्य अभावात् अनुपलम्भात् च बिम्बापेक्षया प्रतिबिम्बं नाम किञ्चित् अधिकं नास्ति तथा न दृश्यते न हि मूर्तमध्ये मूर्तान्तरं सम्भवति आदर्शः दर्पणः एकं मूर्तम् आदर्शः एकं मूर्तं तत्र मूर्तान्तरं तु न सम्भवति किञ्च शरावस्थम् उदकं भूमेः उपरि नाभिदघ्ने धारयित्वा तस्य उपरिष्टात् अरत्नि दघ्ने स्वमुखं कुर्वन् उदकस्य अधस्तात् अरत्नि मात्रे मुखप्रतिबिम्बं पश्यति तस्मिंश्च देशे पार्श्वस्थाः पुरुषाः न कञ्चिदपि पश्यन्ति तेन दृश्यादर्शन निरस्तः प्रतिबिम्बाख्या अर्थः न शक्यः अभ्युपगन्तुं तत्र वदति प्रतिबिम्बं नाम किञ्चित् वस्तु नास्ति कथं शरावस्थम् उदकं किञ्चित् वस्तु नास्ति इत्युक्ते बिम्बव्यतिरिक्ततया किञ्चित् नास्ति बिम्बव्यतिरिक्ततया प्रतिबिम्बं नाम किञ्चित् नास्ति इदं सर्वेषु सिद्धान्तेषु वर्तते किल बिम्बापेक्षया अतिरिक्तं प्रतिबिम्बं तु नास्ति यदि अस्ति तर्हि वदति शरावे किञ्चित् जलमस्ति इदं जलं भूमेः उपरि नाभिदघ्ने धारयति तत्र नाभिपर्यन्तं दघ्नच् प्रत्ययः तत्र नाभिपर्यन्तम् इदं जलं धारयति शरावस्थं जलं धारयति तस्य उपरिष्टात् नाभिदघ्नम् इदानीं जलं जातं तस्य उपरिष्टात् अरत्नि मात्रे स्वमुखं करोति अरत्नि नाम एतादृश परिमाणं भवति हस्तेन एवं परिमाणं क्रियते अरत्नि परिमाणम् इत्युच्यते अरत्नि दघ्ने अरत्नि परिमाणे स्वमुखं करोति उदकस्य अधस्तात् अरत्नि मात्रे मुखप्रतिबिम्बं पश्यति एवं शरावस्थं जलम् अत्र मध्ये स्वीकृत्य मुखं तावत् अरत्नि दघ्नं कृत्वा उदकस्य अधस्तात् अरत्नि मात्रे मुखप्रतिबिम्बं पश्यति उदकमस्ति किल उदकस्य अधस्तात् अरत्नि मात्रे मुखप्रतिबिम्बं पश्यति तस्मिन् देशे पार्श्वस्थाः पुरुषाः न किञ्चिदपि पश्यति अयं जलं स्वीकृत्य स्वयं पश्यति पार्श्वस्थाः पुरुषाः सन्ति किल ते किमपि न पश्यन्ति एवं किमर्थम् उक्तमिति चेत् जलं यदि नीचैः वर्तते अयं पश्यति चेत् स्वमुखं तदानीम् अन्येपि पश्येयुः अत एव शरावस्थं जलं हस्ते गृहीत्वा स्वस्य समीपे स्थापयित्वा यदि पश्यति तर्हि स्वमुखं स्वेनैव दृश्यते अन्येन न दृश्यते तर्हि
यदि प्रतिबिम्बाख्य पदार्थः अतिरिक्तः स्यात् तर्हि अन्येनापि दृश्येत, अतः नास्ति। दृश्यादर्शनम् इत्युक्तं। दृश्यादर्शनं नाम घटः अस्माकं पुरस्ताद् वर्तते, घटः अस्माभिः दृश्यते, अन्येन न दृश्यते इति तु नास्ति। नास्ति, अवगतं वा? तदेव अत्र वदति तथा एकमेव मुखं भिन्नेषु आदर्शेषु युगपत् दृश्यते इति उक्तं। पूर्वमुक्तमस्ति। तस्मात् आदर्श तेजसा जलेन च प्रतिहतं नायनं तेजः परावृत्य गृह्णाति इति युक्तम्। आदर्शे तेजः वर्तते, तत्र आदर्श तेजसा प्रतिहतं नायनं तेजः परावृत्य गृह्णाति। नायनं तेजः अस्माकं नयनस्थं तेजः पुरतः विद्यमानं गृह्णाति सामान्यतः। तत्र आदर्शे पुरतः स्थिते सति इदं तेजः आदर्शं प्रति गच्छति, तत्र परावर्तते। परावर्तते चेत् स्वमुखमेव गृह्णाति, स्वमुखमेव दर्पणस्थतया गृह्णाति। आदर्शतया नैयायिकैः एवमेव अङ्गीक्रियते। एवं नैयायिकैः अङ्गीक्रियते। केवलं द्वैतने एव अत्र पृथक् सत्यत्वम् अङ्गीक्रियते। सत्यत्वं तु अङ्गीक्रियते, अस्माभिरपि अङ्गीक्रियते। अस्माभिरपि प्राभाकरैः तत्र प्रतिबिम्ब ज्ञानम् अस्ति किल, तत् ज्ञानं यथार्थमिति स्वीक्रियते, परन्तु प्रतिबिम्बः इति कश्चन पदार्थः अस्माभिरपि न स्वीक्रियते। प्रतिबिम्बः इति कश्चन पदार्थः अतिरिक्तः इति विशिष्टाद्वैतिभिः न स्वीक्रियते। परन्तु तर्हि कस्य सत्यत्वम् अङ्गीक्रियते? ज्ञानं यथार्थमिति उच्यते। ज्ञानं तावत् अयथार्थं नास्ति। ज्ञानम् अयथार्थं नास्ति इत्युच्यते। इयं रीतिः सर्वैरपि स्वीकर्तव्या। नायनं तेजः बहिर्गच्छति, दर्पणेन प्रतिहतं भवति, दर्पणस्तु स्वच्छो भवति, दर्पणः स्वच्छो भवति इत्यादिकं तु सर्वैरपि स्वीक्रियते। अतः प्रतिहतं तेजः किं करोति? तत्र मुखं गृह्णाति चेत् दर्पणस्थतया गृह्णाति, अत एव अयथार्थज्ञानमिदं। दर्पणस्थतया मुखं गृह्णाति, अतः अयथार्थज्ञानमिति वदन्ति। तस्मात् अनैकान्तिकः नानादेश उपलम्भः भवति चेत् नानात्वं वक्तव्यमिति नास्ति। नानादेश उपलम्भः अस्ति चेदपि आदर्शजलादौ मुखस्य उपलम्भः वर्तते चेदपि मुखभेदः नास्ति इति। ननु सवितुः सान्निध्य अध्यासात् युक्ता नानादेशावगतिः शब्दे तु कथम् इति। सविता सर्वत्र सन्निहितः, सविता तावत् सन्निहितः नाम कामरूपे वर्तमानः कश्चन विन्ध्यनिलयः कश्चन। उभयोरपि सविता एकः भिन्न भिन्न देशे दृश्यते। उभयोरपि सविता एकः भिन्न भिन्न देशे दृश्यते। अवगतं वा? तत्र सवितुः सान्निध्य अध्यासात् युक्ता नानादेशावगतिः। सविता सर्वत्र अस्ति इति अध्यासः वर्तते, परन्तु शब्दस्य कथम् इति चेत् सर्वगतत्वात्। सर्वगतो हि शब्दः भिन्नदेशैः ध्वनिभिः स्वे स्वे द्वेषे अभिव्यज्यमानः भिन्नदेशः अवभासते। भिन्नदेशः भिन्न देशे शब्दः अवभासते। शब्दः सर्वगतः। ध्वनयो हि श्रोत्रदेशम् आगत्यापि शब्दं व्यञ्जयन्तः। सोत्पत्तिदेशम् इव इति पाठः अस्ति। सोत्पत्तिदेशमेव शब्दं भासयन्ति इति दर्शनबलात् अभ्युपगम्यते। सोत्पत्ति देशमेव इति अयम् आशयः। ध्वनयः शब्द अभिव्यञ्जकाः, ते सोत्पत्ति देशे एव शब्दं भासयन्ति। सोत्पत्ति देशमेव शब्दं स्वं शब्द ध्वनिः। ध्वन्युत्पत्ति देश विशिष्टाः ये शब्दाः
देशान्तरे वर्तमानाः ये शब्दाः तान् न भासयन्ति इति दर्शनबलात् अभ्युपगम्यते। अवगतं वा? इति दर्शनबलात् अभ्युपगम्यते। ननु प्राप्यकारी श्रोत्रं न च ध्वन्युत्पत्तिदेशः श्रोत्रेण प्राप्यते इति कथं श्रोत्रेण ग्रहणम्? श्रोत्रं तावत् प्राप्यकारी भवति। श्रोत्रं प्राप्यकारी भवति किल? श्रोत्रं प्राप्य करोति, वस्तु प्राप्य भासयति। ध्वनि उत्पत्ति देशः श्रोत्रेण कथं प्राप्तुं शक्यते? ध्वनेः उत्पत्ति देशः श्रोत्रेण कथं प्राप्यते इति पुनः वदामि वा? ध्वनिः यत्र कुत्रापि उत्पद्यते, श्रोत्रं तावत् प्राप्यकारी। प्राप्यकारी नाम श्रोत्रं विषयं गत्वा गृह्णाति इति पृष्टं। तर्हि विषयं प्रति श्रोत्रं कथं गच्छेत्? न च ध्वन्युत्पत्तिदेशः श्रोत्रेण प्राप्यते, श्रोत्रं विषयं प्रति कथं गच्छेत् इति चेत् तत्र वदति तदग्रहे च कथं तद्विशिष्टशब्दग्रहः। पश्यन्तु, शब्दो विषयः, शब्दस्तु सर्वगतः, श्रोत्रेपि शब्दसम्बन्धः भवितुमर्हति। परन्तु यत्र ध्वनिः उत्पद्यते तत्रैव शब्दः गृह्यते इति भवता उक्तम्। अत एव देशान्तरे शब्दः न गृह्यते इति। अत्र पृच्छति ध्वन्युत्पत्तिदेशविशिष्टशब्दः श्रोत्रेण कथं प्राप्यते? श्रोत्रं तत्र गच्छति वा इति पृष्टम्। तदेव प्राप्यकारित्वं खलु आचार्य। प्राप्यकारित्वम् अप्राप्यकारित्वम् इति अस्ति किल? प्राप्यकारित्वं नाम इन्द्रियं तत्र गत्वा गृह्णाति इत्यर्थः। तर्हि अत्र का अनुभूतिः? अत्र का अनुभूतिः इत्युक्तौ श्रोत्रं तावत् प्राप्यकारी भवति। ध्वनि उत्पत्तिदेशः श्रोत्रेण न प्राप्यते। ध्वनिः यत्र उत्पद्यते तद्देशः श्रोत्रसम्बद्धो नास्ति। परन्तु श्रोत्रं गच्छति खलु? श्रोत्रं कथं गच्छति इति पृच्छति भोः। श्रोत्रं कथं गच्छति इति पृच्छति। श्रोत्रं कथं गच्छति? श्रोत्रं गच्छति वा? तत्रैव ध्वनिः जायते वा इति पृच्छति। प्रश्नः कर्तुं शक्यते किल? शब्दस्तु सर्वगतः, शब्दस्तु सर्वगतः, सर्वगतशब्दश्चेत् श्रोत्रेण गृह्यते, चिन्ता नास्ति। यतः श्रोत्रदेशेपि शब्दः अस्ति, परन्तु सर्वगतः शब्दः श्रोत्रेण गृह्यते चेत् देशान्तरे वर्तमान शब्दः अपि श्रूयेत इति प्रश्नः जातः। तदर्थं किम् उक्तं? यस्मिन् देशे ध्वनिः अभिव्यञ्जयति तद्देश विशिष्टः शब्दः एव गृह्यते इत्युक्तं। तत्र कथं श्रोत्रं प्राप्नोति इति प्रश्नः उच्यते। नायं श्रोत्रतः तद्विशिष्ट शब्दप्रत्ययः, श्रोत्रेण ध्वनि विशिष्ट शब्दप्रत्ययः न जायते। श्रोत्रं हि स्वदेशस्थितं शब्दं बोधयति। श्रोत्रं स्वदेशस्थितं शब्दं बोधयति। शब्दस्तु सर्वत्र वर्तते, शब्दस्तु सर्वत्र वर्तते। श्रोत्रं स्वदेशस्थितं शब्दं बोधयति, न देशविशिष्टं बोधयति। अस्मिन् देशे शब्दः अस्ति इति न बोधयति, किन्तु स्वरूपमात्रेण बोधयति। श्रोत्रं तु शब्दं बोधयति, एतद्देशे शब्दः अस्ति इति श्रोत्रं न बोधयति। यस्याः दिशः ध्वनयः आगताः, यस्याः दिशः ध्वनयः आगताः तद्देश तद्दिक् विशिष्टं शब्दं बोधयन्ति इति। तद्दिक् विशिष्ट यतस्तु दिशः आगताः ध्वनयः तया विशिष्टं शब्दं बोधयन्ति। इदानीं कश्चन भेदः। श्रोत्रं तु देशविशिष्टं शब्दं न बोधयति, दिग्विशिष्टं शब्दं बोधयति। कथं? सा हि दिक् श्रोत्र प्राप्ता शक्यते श्रोत्रेण गृहीतुं। सा दिक् श्रोत्रं प्राप्ता। कथं प्राप्ता इति चेत् यस्याः दिशः, पंचमी भक्ति, तत्र ध्वनयः आगताः सन्ति, तद्दिक् विशिष्टं शब्दं श्रोत्रं गृह्णाति। तत्र प्रश्नः भवति, दिक् गृह्यते वा?
शब्दः गृह्यते श्रोत्रेण वयं अनुभवामः इति चेत् तत्र वदति यद्यपि न स्वातन्त्र्येण दिशा श्रोत्रग्राह्यत्वं दिक् श्रोत्रग्राह्या इति केनापि नानुभूयते किल चेत् स्वातन्त्र्येण नानुभूयेत तथापि रावे गृह्यमाणे तद्विशेषणतया दिगपि श्रोत्रेण गृह्यते इति दृष्टत्वात् अङ्गीक्रियते कालवत् रावो नाम शब्दः शब्दः यदा गृह्यते तद्विशेषणतया दिगपि गृह्यते जनः झटिति वदति इतः अयं शब्दः आगच्छति अनन्तरं प्रश्नः जायते वा कस्मात् शब्दः आगच्छति न भ्रमश्चेत् संशयश्चेत् कदाचित् भवितुमर्हति सामान्यतः अयं शब्दः कस्मात् आगच्छति इति जनाः अवगच्छन्ति अतः दिक्कपि विशेषणतया तत्र भाति अयं नूतनः विषयः तत्र उदाहरणं वदति कालवत् कालः गृह्यते किल सर्वेषु प्रत्यक्षेषु कालः विशेषणतया गृह्यते कालः विशेषणतया गृह्यते अयं घटः इत्युक्तौ एतत् कालवृत्तिः घटः इत्यर्थः एवं किल अयं घटः इति किल प्रत्यक्षं भवति एतत् कालवृत्तिः घटः इति तदेव वदति तथापि रावे गृह्यमाणे तद्विशेषणतया दिगपि श्रोत्रेण गृह्यते इति दृष्टत्वाद् अङ्गीक्रियते कालवत् यथा हि कालः न स्वातन्त्र्येण इन्द्रियैः गृह्यते कालस्तु इन्द्रियेण स्वातन्त्र्येण न गृह्यते अयं कालः इति परन्तु अयं घटः सः घटः इति ज्ञाने कालः अपि विषयः सः घटः इति तु प्रत्यक्षं न भवति सोऽयं घटः इति तु प्रत्यक्षं भवितुमर्हति तेषु स्थलेषु विषयेषु स्वेषु गृह्यमाणेषु स्वेषु स्वकीयेषु विषयेषु गृह्यमाणेषु तद्विशेषणतया सर्वैरपि इन्द्रियैः गृह्यते तद्वत् दिगपि शब्दविशेषणतया गृह्यते इति एतैः उच्यते तदेव अत्र निरूपयति ध्वनयश्च क्रमेण मन्दीभवन्तः प्रत्यासन्नात् दूरात् दूरतराच्च देशाद् आगताः तीव्रं मन्दं मन्दतरञ्च शब्दं बोधयन्ति ध्वनीनाम् अयं स्वभावः क्रमेण मन्दीभवन्ति पार्श्वे वर्तमानः जनः सम्यक् गृह्णाति प्रत्यासन्नात् दूरात् दूराच्च देशाद् आगताः प्रत्यासन्नदेशाद् आगताश्चेत् ध्वनयः तीव्रं बोधयन्ति दूराद् आगताश्चेत् ध्वनयः मन्दं बोधयन्ति दूरतराच्च आगताः ध्वनयः मन्दतरं बोधयन्ति शब्दं बोध विशेषः वर्तते मन्दबोधः तीव्रबोधः मन्दतरबोधः बोधविशेषाच्च ध्वन्युत्पत्तिदेशः प्रत्यासन्न दूरादिरूपेण अनुमानात् हृदयदेशम् आगच्छन्ति ध्वन्युत्पत्तिदेशः प्रत्यासन्न दूरादिरूपेण हृदयदेशम् आगच्छन्ति तत्र यस्य शब्दस्य परमार्थदेशः श्रोत्रदेशः तस्य अग्रहणात् दिग्विशिष्टस्य शब्दस्वरूपस्य ध्वन्युत्पत्तिदेशस्य च ग्रहणात् तयोः संसर्गभ्रमाद् एवं विधः प्रत्ययो भवति प्राच्यां दिशि एतावदन्तराळे शब्दः इति तस्माद् अभिव्यञ्जकदेशभेदाद् उपपन्नं नित्यस्यापि नानादेशोपलम्भनमिति अदोषः इति अत्र किं वदति पूर्वम् उक्तं किल दिग्विशेषोऽपि अत्र भासते इति तत्र किञ्चित् अधिकतया निरूपणं करोति अमुं विषयं श्वः पश्यामः।